श्री श्रीमहासरस्वतीसहस्रनामस्तोत्रम् गणपतिध्यानम् शुक्लाम्भरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये श्रीमहागणपतये नमः गुरुध्यानम् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात्परं ब्रह्मा तस्मै श्रीगुरवे नमः शिवादिगुरुभ्यो नमः श्रीमहासरस्वतीसहस्रनामस्तोत्रम् ध्यानम् श्रीमच्चन्दन चर्चितोज्ज्वलवपुः शुक्लाम्बरामल्लिका मालालालितकुन्तलां प्रविलसन्मुक्तावलीशोभनां सर्वज्ञाननिधानपुस्तकधरा रुद्राक्षमालाङ्कितां वाग्देवी वदनाम्बुजे वसतु मे त्रैलोक्यमाताशुभां लं पृथिवियात्मिकायै गन्धं समर्पयामि अम् आकाशात्मिकायै पुष्पैः पूजयामि यं वाय्वात्मिकायै धूपमाग्रापयामि रं अग्न्यात्मिकायै दीपं सन्दर्शयामि वं अमृतात्मिकायै अमृतं महानैवेद्यं निवेदयामि सं सर्वात्मिकायै सर्वोपचारपूजान्समर्पयामि श्रीनारद उवाच परमेशान सर्वलोकैकनायका कथं प्रसन्ना प्रसन्नापरमेष्ठिनः कथं देव्या महावाण्याः सतत्प्रापसुदुर्लभम् एतन्मे वदतत्त्वेन महायोगीश्वरप्रभो सनत्कुमार उवाच सादुपृष्ठं त्वया ब्रह्मन् गुह्याद्गुह्यमनुत्तमम् भयानुगोपितं यत्नाद् इदानीं सत्प्रकाश्यते पुरा पितामहं दृष्ट्वा जगत्स्थावरजङ्गमम् निर्विकारम् निराभासम् स्तम्भीभूतमचेतसम् सृष्ट्वा त्रैलोक्यमखिलम् वागभावात्तथाविधम् आधिक्या भावतः स्वस्य परमेष्टि जगद्गुरुः दिव्यवर्षायुतम् तेन तपो दुष्करमुत्तमम् ततः कदाचित्सञ्जाता वाणी सर्वार्थशोभिता अहमस्मि महाविद्या सर्ववाचामधीश्वरी मम नाम्नां सहस्रं तु उपदेक्ष्याम्यनुत्तमम् अनेन संस्तुतानित्यम् पत्नी तव भवाम्यहम् त्वया सृष्टं जगत्सर्वं वाणीयुक्तं भविष्यति इदं रहस्यं परमम् मम नाम सहस्रकम् सर्वपापोगशमनं महासारस्वतप्रदम् महाकवित्वदं लोके वागीशत्वप्रदायकं त्वं वा परः पुमान्यस्तु तवेनानेन तोषये तस्याहं किङ्करी साक्षाद् भविष्यामि न संशयः इत्युक्त्वान्तर्धदेवाणी तदारभ्य पितामहः स्तुत्वास्तोत्रेण दिव्येन तत्पतित्वमवात्मवान् वाणीयुक्तं जगत्सर्वं तदारभ्याभवन्मुने तत्तेऽहं सम्प्रवक्ष्यामि शृणु यत्नेन नारदा सावधानमना भूत्वा क्षणं शुद्धो मुनीश्वरः वाग्वाणी वरदा वन्ध्या वरप्रदा वृत्तिर्वागीश्वरीवार्ता वरा वागीशवल्लभा विश्वेश्वरी विश्वबन्ध्या विश्वेशप्रियकारिणी वाग्वादिनी च वाग्देवी वृद्धिदा वृद्धिकारिणी वृद्धिर्वृद्धा विषघ्नी च वृष्टिर्वृष्टिप्रदायिनी विश्वाराध्या विश्वमाता विश्वधात्री विनायका विश्वशक्तिर्विश्वसारा विश्वा विश्वविभावरी वेदान्तवेदिनीवेद्या वित्ता वेदत्रयात्मिका वेदज्ञा वेदजननी विश्वा विश्वविभावरी वरेण्या वाङ्मयी वृद्धा विशिष्टप्रियकारिणी विश्वतो वदनाव्याप्ता व्यापिनी व्यापकात्मिका व्याळघ्नि व्यालभूषाङ्गी विरजा वेदनायिका वेदवेदान्तसंवेध्या वेदान्तज्ञानरूपिणी विभावरी च विक्रान्ता विश्वामित्राविधिप्रियां वरिष्ठा विप्रकृष्टा च विप्रवर्यप्रपूजिता वेदरूपा वेदमयी वेदमूर्तिश्च वल्लभा गौरी गुणवती गोप्या गन्धर्वनगरप्रिया गुणमाता गुहान्तस्था गुरुरूपा गुरुप्रिया गिरिविद्या गानतुष्टा गायकप्रियकारिणी गायत्री गिरिशाराध्या गीर्गिरीशप्रियङ्करी गिरिज्ञाज्ञानविद्या च गिरिरूपा गिरीश्वरी गीर्माता गणसंस्तुत्या गणनीयगुणान्विता गूढरूपा गुहागोप्या गोरूपा गौर्गुणात्मिका गुर्वी गुर्वम्बिकागुह्या गेयजा गृहनाशिनी गृहिणी गृहदोषघ्नी ग्रह गवग्मी गुरुवत्सला गृहात्मिका गृहाराध्या विनाशिनी, गङ्गा गिरिसुता गम्या गजयाना गुहस्तुता, गरुडासनसंसेव्या गोमती गुणशालिनी शारदा शाश्वती शैवी शाङ्करी शङ्करात्मिका श्रीः शर्वाणीशतग्नी च शरच्छन्द्रनिभानना शर्मिष्ठ शमनघ्नी च शतसाहस्ररूपिणी शिव शम्भुप्रिया श्रद्धा श्रुतिरूपा श्रुतिप्रिया शुचिष्मती शर्मकरी शुद्धिदा शुद्धिरूपिणी शिवा शिवङ्करी शुद्धा शिवाराध्या शिवात्मिका श्रीमती श्रीमयी श्राव्या श्रुतिः श्रवणगोचरा शान्तिः शान्तिकरी शान्ता शान्ताचारप्रियङ्करी शीललभ्या शीलवती श्रीमाता शुभकारिणी शुभवाणी शुद्धविद्या शुद्धचित्तप्रपूजिता श्रीकरी श्रुतपापघ्नी शुभाक्षी शुचिवल्लभा शिवेतरघ्नी शभरी श्रवणीयगुणान्विता शारीशिरीशपुष्पाभा शमनिष्ठा शमात्मिका शमान्विता शमाराध्या शिथिकण्ठप्रपूजिता शुद्धिः शुद्धिकरीश्रेष्ठा श्रुतानन्ता शुभावहा सरस्वती च सर्वज्ञां सर्वसिद्धिप्रदायिनी सरस्वती च सावित्री सन्ध्या सर्वेप्सितप्रदां सर्वार्तिघ्नी सर्वमयी सर्वविद्याप्रदायिनी सर्वेश्वरी सर्वपुण्यां सर्गस्थित्यन्तकारिणी सर्वाराध्या सर्वमाता सर्वदेवनिषेविताम् सर्वैश्वर्यप्रदासत्या सती सत्त्वगुणाश्रया स्वरक्रमपदाकारा सर्वदोषनिषूदिनी सहस्राक्षीसहस्रास्य सहस्रपदसंयुता सहस्रहस्ता सहस्रगुणालङ्कृतविग्रहा सहस्रशीर्षा सद्रूपा स्वधा स्वाहासुधा मयि షడ్గ్రంథిభేది సేవ్యాలో పూజిత స్తుతితిమతి సాధ్యా సవిత్ర ప్రియకారిణి సవితృప్రియకారిణీ సంశయ్ది సాంఖ్యవేద్యా సంఖ్యా సదీశ్వరీ సిద్ధిదా సిద్ధసంపూజ్యాసిద్ధి ప్రదాయనీ సర్వావక్తిపత్ప్రదాయ सर्वाशुभग्नी सुखदां सुखासंवित्स्वरूपिणी सर्वसम्भीषणि सर्वजगत्मोहिनी तथा सर्वप्रियङ्करी सर्वशुभदा सर्वमङ्गला सर्वमन्त्रमयी सर्वतीर्थपुण्यफलप्रदा सर्वपुण्यमयी सर्वव्याधिग्नी सर्वकामदा सर्वविघ्नहरी सर्ववन्दिता सर्वमङ्गला सर्वमन्त्रकरी सर्वलक्ष्मीः सर्वगुणान्विता सर्वानन्दमयी सर्वज्ञानदा सत्यनायिका सर्वज्ञानमयी सर्वराज्यदा सर्वमुक्तिदा सुप्रभा सर्वदा सर्वलोकवशङ्करी सर्व सुभगा सुन्दरी सिद्धा

सरोजासनवल्लभा सरोरुहाभा सर्वाङ्गी सुरेन्द्रादिप्रपूजिता महादेवी महेशानी महासारस्वतप्रदा महासरस्वतीमुक्ता मुक्तिदामलनाशिनी महामन्त्रमयी महा मही महालक्ष्मीर्महाविद्या माता मातामन्दरवासिनी मन्त्रगम्या मन्त्रमाता महामन्त्रफलप्रदा महामुक्तिर्महानित्या महासिद्धिप्रदायिनी महासिद्धमहामाता महदाकारसंयुता महामहेश्वरी मूर्तिः मोक्षदा मणिभूषणा मेनका मानिनी मान्या मृत्युघ्नी मेरुरूपिणी मदिराक्षी मदावासा महामाया महामोहामहामाया मातॄणामूर्ध्नि संस्थिता महा मुदावासा महासम्पत्प्रदायिनी मणिपूरैकनिलया महोत्कटा महासूक्ष्मा महाशान्ता महाशान्तिप्रदायिनी मुनिस्तुता मोहन्त्री माधवी माधवप्रिया मा महादेवसंस्तुत्या गणपूजिता मृष्टान्नदा च माहेन्द्री महेन्द्रपददायिनी मतिर्मतिप्रदा मेघा मर्त्यलोकनिवासिनी मुख्या महानिवासा च महाभाग्यजनाश्रिता महिला महिमा मृत्युहारी मेधाप्रदायिनी मेध्या महावेगवती महामोक्षफलप्रदा महाप्रभाभा महती महादेवप्रियङ्करी महापोष महर्धिश्च मुक्ताहारविभूषणा माणिक्यभूषणामन्त्रा मुख्यचन्द्रार्धशेखर मनोरूपा मनःशुद्धिः मनःशुद्धिप्रदायिनी महाकारुण्यसम्पूर्णा मनोनमनवन्दिता महापातकजालघ्नी मुक्तिदामुक्तभूषणां मनोन्मणि महास्थूला महाक्रतुफलप्रदा महापुण्यफलप्राप्य मायात्रिपुरनाशिनी महानस महामेघा महामोदामहेश्वरी मालाधरी महोपाया महातीर्थफलप्रदा महामङ्गलसम्पूर्णा महादारिद्र्यनाशिनी महामघा महामेघ महाकाली महाप्रिया महाभूषा महादेहा महाराज्ञी मुदालय भूरिदा भाग्यदा भोग्या भोग्यदा भोगदायिनी भवानी भूतिदा भूतिः भूमिर्भूमिसुनायिका भूतधात्री भयहरी भक्तसारस्वतप्रदा भुक्तिर्भुक्तिप्रदा भेक्ति भक्तिर्भक्तिप्रदायिनी भक्तसायुज्यदा भक्तस्वर्गदा भक्तराज्यदा भवाराध्या, भाग्या सज्जनपूजिता भवस्तुत्या भानुमती भवसागरतारिणी भूतिर्भूषा च भूतेशी फाललोचनपूजिता भूता भव्या भविष्या च भवविद्या भवात्मिका बाधापहारिणी बन्धुरूपा भुवनपूजिता भवज्ञे भक्तिलव्या च भक्तरक्षणतत्परा भक्तार्तिशमनी भाग्यां भोगदानकृतोद्यमां भुजङ्गभूषणा भीमां भीमाक्षी भीमरूपिणी भाविनी भ्रातृरूपा च भारती भवनायिका भाषा भाषावती भीष्मा भैरवी भी भैरवप्रिया भूतिर्भासितसर्वाङ्गी भूतिदा भूतिनायिका भास्वती भगमाला च भिक्षादानकृतोद्यमा भिक्षुरूपा भक्तिकरी भक्तलक्ष्मीप्रदायिनी भ्रान्तिज्ञा भ्रान्तिरूपा भूतिदा भूतिकारिणी भिक्षणीया भिक्षुमाता भाग्यवदृष्टिगोचरा भोगवती भोगरूपा भोगमोक्षफलप्रदा भोगश्रान्ता भाग्यवती भक्ताघौघविनाशिनी ब्राह्मी ब्रह्मस्वरूपा च बृहती ब्रह्मवल्लभा ब्रह्मदा ब्रह्ममाता च ब्रह्माणी ब्रह्मदायिनी ब्रह्मेशी ब्रह्मसंस्तुत्या ब्रह्मवेद्या बुधप्रिया बालेन्दुशेखराबाला बलिपूजाकरप्रिया बलदा बिन्दुरूपा च बालसूर्यसमप्रभा ब्रह्मरूपा ब्रह्ममयी ब्रह्ममण्डलमध्यगा ब्रह्माणि बुद्धिदा बुद्धिः बुद्धिरूपा बुधेश्वरी बन्धक्षयकरी बाधनाशनी बन्धुरूपिणी बिन्द्वालया बिन्दुभूषा बिन्दुनादसमन्विता बीजरूपा बीजमाता ब्रह्मण्या ब्रह्मकारिणी बहुरूपा बलवती ब्रह्मजा ब्रह्मचारिणी బ్రహ్మస్తుత్యా బ్రహ్మవిద్యా బ్రహ్మాండా బ్రహ్మేష బ్రహ్మ సంస్థిత విష్ణుపా్రహ్మ విష్శ సంస్థి బుద్ధిపాభుదేశీ బందీబ విమోచనీ అనంత అనంతనందనంతచంద్రనిభాననా अनन्तमहिमा घोराम् अनन्तगम्भीरसंमिताम् अदृष्टादृष्टदानन्त अदृष्टभाग्यफलप्रदा अरुन्धत्य व्ययीनाथाम् अनेकसद्गुणसंयुताम् अनेकभूषणादृश्याम् अनेकलेखनिषेविताम् अनन्तानन्तसुखदा घोराघोरस्वरूपिणी अशेष देवतारूपा अमृतरूपामृतेश्वरी अनवध्यानेकहस्ताः अनेकमाणिक्यभूषणा अनेकविघ्नसंहर्त्री क्यनेकाभरणान्विताम् अविद्याज्ञानसंहर्त्री ह्यविद्याजालनाशिनी अभिरूपानवध्याङ्गी ह्यप्रत्यर्कगतिप्रदाम् अकळङ्कारूपिणी च यनुग्रहपरायणाम् अम्बरस्थाम्बरमयाम् अम्बरमालाम्बुजेक्षणाम् अम्बिकाब्जकराब्जस्थाम् अंशुमत्यंशुशतान्विता अम्बुजानवराखण्डा अम्बुजासनमहाप्रिया अचरामरसंसेव्या अजरसेवितपद्युगा अथुलार्थप्रदार्थैक्या अत्युदारत्वभयान्विता अनाथवत्सलानन्त प्रियानन्तेऽप्सितप्रधा अम्बुजाक्ष्यम्बुरूपा अम्बुजातोद्भवमहाप्रिया अखण्डात्वमरस्तुत्या अमरनायकपूजिता अजेया అజ్ఞాననాశిన్యీష్టదాఘనలక్ష్మీనాశిని తనంతసారా అనంతశ్రీ అనంత విధి విధిపూజిత అభీష్టామర్త్యసంపూజ్యా హస్తయ వివర్జిత ఆస్తికస్వాంతనిలయా అస్త్రూపా అస్త్రవతి త

जातिर्जया जिता जप्या जपन कारिणी जीवनी जीवन निलिया जीवाख्या जीवधारिणी ज्या जपवती जाति जयप्रदा जनार्दन प्रियकरी जोशनीया जगत्स्थिता जगज्ज्येष्ठा जगन्माया जीवनत्राणकारिणी ಜೀವಾಲತಿ ಜೀವಜನ್ಮೀ ಜನ್ಮ ನಿಬರ್ಹಣೀ ಜಾಡ್ಯ ವಿಧ್ವಂಸನಕರೀ ಜಗದ್ದೋ ನಿರ್ಜಯಾತ್ಮಿಕ ಜಗದಾನಂದ ಜನನಿ, ಜಂಬೂೂಷ್ಟ ಜಲಜೇಕ್ಷಣ ಜಯಂತೀ ಜಪೂಗ್ನೀ ಜನಿತ ಜ್ಞಾನ ವಿಗ್ರಹ ಜಟಾ ಜಟಾವತಿ ಜಪ್ಯಾ ಜಪಕರ್ತೃ

जगद्बीजा जयाबास, वासा जन्मभूर्जन्मनाशिनी जन्मान्त्यरहिता जैत्री जगद्ध्योनिर्जपात्मिका जयलक्षणसम्पूर्णा जयदानकृतोध्यमा जम्भराध्यादिसंस्तुत्या जम्भारिपलधायिनी जगत्त्रयहिताज्येष्ठा जगत्त्रयवशङ्करी जगत्त्रयाम्बा जगति ज्वाला ज्वालितलोचना ज्वालिनी ज्वलनाभासा ज्वलन्ती ज्वलनात्मिका जितारातिसुरस्तुत्या जितक्रोधा जितेन्द्रिया जरामरणशून्या च जनित्री जन्मनाशिनी जलमयी जलजासनवल्लभा जलजस्था जपाराध्या जनमङ्गलकारिणी कामिने कामरूपा च काम्या कामप्रदायिनी कमौळे कामदाकर्त्री क्रतुकर्मफलप्रधा क्रियारूपा कार्यकारणरूपिणी करुणारूपा केवलामरसेविता

कमनीय जटान्विता करपद्मा कराभीष्टप्रदा क्रतुफलप्रदा कौशिकी कोशदा अकाव्या कर्त्री कोशेश्वरी कृशा कूर्मयाना कल्पलता कालकूटविनाशिनी कल्पोध्यानवती कल्पकारिणी कल्प कदम्बकुसुमाभासा कदम्बकुसुमप्रिया कदम्बोध्यानमध्यस्था कीर्तिदा कीर्तिभूषणा कुलमाता कुलावासा कुलाचारप्रियङ्करी कुलानाथा कामकला कळानाथाकलेश्वरी कन्दमन्दारपुष्पाभा कबर्धस्थितचन्द्रिका कवित्वदा काव्यमाता कविमाता कलाप्रदा तरुणी तरुणी तरुणीता ताराधिपसमानना तृप्तिः तृप्तिप्रदा तर्क्या तपनीतापनी तथा तर्पणी तीर्थरूपा च त्रिदशा त्रिदशेश्वरी त्रिदिवेशी त्रिजननी त्रिमाता त्र्यम्बकेश्वरी त्रिपुरा त्रिपुरेशानी त्र्यम्बिका त्रिपुराम्बिका त्रिपुरश्रीः त्रयीरूपा त्रयीवेद्या त्रयीश्वरी त्रय्यन्तवेदिनी ताम्रा तापत्रितयहारिणी तमालसदृशी त्राता त्रैलोक्यव्यापिनी तृप्ता तृप्तिकृत्तत्वरूपिणी तुर्या त्रैलोक्यसंस्तुत्या त्रिगुणा त्रिगुणेश्वरी त्रिपुरघ्नी त्रिमाता च त्र्यम्बका त्रिगुणान्विता तृष्णाच्छेदकरी तृप्ता तीक्ष्णा तीक्ष्णस्वरूपिणी तुला तुलादिरहिता तत्तद्ब्रह्मस्वरूपिणी त्राणकर्त्री त्रिपापघ्नी त्रिदश त्रिदशान्विता तथ्या त्रिशक्तिस्त्रिपदा तुर्या त्रैलोक्यसुन्दरी तेजस्करी त्रिमूर्त्याध्या तेजोरूपा त्रिधामता त्रिचक्रकर्त्री त्रिभगा तुर्यातीतफलप्रदा तेजस्विनी तापहारी तापोपप्लवनाशिनी तेजोगर्भा तपःसारा त्रिपुरारिप्रियङ्करी तन्वी तापसन्तुष्टा तपनां गजभीतिनुत् त्रिलोचना त्रिमार्गा तृतीया त्रिदशस्तुता त्रिसुन्दरी त्रिपथगा तुरीयपददायिनी शुभा शुभावतीशान्ता शान्तिदा शुभदायिनी शीतला शूलिनीशीता श्रीमती च शुभान्विता योगसिद्धिप्रदा योग्या यज्ञेन परिपूरिता यज्या यज्या यक्षि यज्ञा यज्ञमयी यक्षी यक्षिणी यक्षिवल्लभा यज्ञप्रिया यज्ञपूज्या यज्ञतुष्टा यमस्तुता यामिनी यप्रभा या याम्या यशस्करी यज्ञकर्त्री यज्ञरूपा यशोदा यज्ञसंस्तुता यज्ञफलदा यज्ञ योगयोनिर्यजुस्तुता यमिसेव्यायमाराध्या यमिपूज्या यमीश्वरी योगिनी योगरूपा च योगकर्तृप्रियङ्करी योगयुक्ता योगमयी योगयोगीश्वराम्बिका योगज्ञानमयी योनिर्यमाध्यष्टाङ्गयोगता यन्त्रिताघौघसंहारा यमलोकनिवारिणी यष्टिव्यष्टिशसंस्तुत्या यमाध्यष्टाङ्गयोगयुक् योगीश्वरी योगमाता योगसिद्धा च योगदा योगारूढा योगमयी योगरूपा यवीयसी यन्त्ररूपा च यन्त्रस्था यन्त्रपूज्या च यन्त्रिता युगकर्त्री युगमयी युगधर्मविवर्जिता यमुना यमिनीयाम्या यमुना जलमध्यगा यातायातप्रशमनि यातनानान्निकृन्तनी योगावासा योगिवन्ध्या यत्तच्छब्दस्वरूपिणी योगक्षेममयी यन्त्रा यावदक्षरमातृका यावत्पदमयी यावच्छब्दरूपा यथेश्वरी यत्तदीया यक्षवन्ध्या यद्विद्या यतिसंस्तुता यावद्विद्यामयी यावद्विद्या बृन्दसुवन्दिता योगिहृत्पद्मनिलया योगिवर्यप्रियङ्करी योगिवन्ध्या योगिमाता योगीशफलदायिनी यक्षवन्ध्या यक्षपूज्या यक्षराजसुपूजिता

योगनायकी योग योगिज्ञानप्रदायक्षी यमबाधाविनाशिनी योगिकाम्यप्रदात्री च योगिमोक्षप्रदायिनी इति नाम्नां सरस्वत्याः सहस्रं समुदीरितम् मन्त्रात्मकं महागोप्यम् महासारस्वतप्रदम् यः पठेत् शृणुयाद्भक्त्या त्रिकालम् साधकः पुमान् सर्वविद्यानिरिहि साक्षात् स एव भवति ध्रुवम् लभते सम्पदः सर्वाः पुत्रपौत्रादिसंयुताः मूकोऽपि सर्वविद्यासु चतुर्मुख इवापरः भूत्वा प्राप्नोति सान्निध्यम् अन्ते धातुर्मुनीश्वर सर्वमन्त्रमयं सर्वविद्यामानफलप्रदम् महाकवित्वदम् पुंसाम् महासिद्धिप्रदायकम् कस्मै चिह्न्नप्रदातव्यम् प्राणैः कण्टगतैरपि महारहस्यं सततं वाणीनामसहस्रकम् सुसिद्धिदम् अस्मदादीनां स्तोत्रम् ते समुदीरितम् श्रीस्कान्दपुराणान्तर्गते सनत्कुमारसंहितायाम् नारदसनत्कुमारसंवादे सरस्वतीसहस्रनामस्तोत्रम् सम्पूर्णम्